उमामहेश्वराष्टकं सङ्गिलकृतं पितामहश्चिरच्छेद प्रवीणकरपल्लव नमस्तुभ्यं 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 महेश्वर। निशुम्भ शुम्भ प्रमुख दैत्यशिक्षण दक्षिणे नमस्तुभ्यं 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 महेश्वरी। शैलराजस्य जामाता शशिरेखावतंसका नमस्तुभ्यं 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 महेश्वर। शैलराजात्मजे माता सातकुम्भ निभप्रभे नमस्तुभ्यं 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 महेश्वरी। भूतनाथ पुराराते भुजङ्गामृतभूषणां नमस्तुभ्यं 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 महेश्वर। पादप्रणतभक्तानां पारिजाता गुणाधिके नमस्तुभ्यं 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 महेश्वरी। हालास्ये सदयामूर्ते हालाहलल सद्गल नमस्तुभ्यं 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 महेश्वर। नितम्बिनी महेशस्य कदम्बवननायिके नमस्तुभ्यं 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 महेश्वरी। इति श्री सङ्गिलकृतं श्री उमामहेश्वराष्टकं सम्पूर्णम्।